अथ श्री रघुत्तम तीर्थ स्तोत्रम् रघुनाथांघ्रियुगल संसक्तम् स्थिरमानसम् संशान्तरूपिणम् दिव्यम् रघुत्तममुपास्महे रघुवर्यकरोद्भूतम् वेदेशकरपूजितम् रघुरामप्रियम् दान्तम् रघुत्तममुपास्महे भावबोधाख्यटिप्पण्याटीका भावमबोधयत् भावबोधाचार्यवर्यम् रघुत्तममुपास्महे श्रीमध्वमतवाराशिचन्दिरम् गुणमन्दिरम् टिप्पण्याचार्यकर्तारम् रघुत्तममुपास्महे हृदयस्थरमानाथपदपद्मसुपूजकम् निराहारम् निष्कलङ्कम् रघुत्तममुपास्महे पिनाकिदक्षिणे तीरे निवसन्तम् महामुनिम् काषायाम्बरसंशोभिरघुत्तममुपास्महे त्रिविक्रमाञ्चितक्षेत्रे निवसन्तम् महाद्युतिम् तुलसीमालसंशोभिरघुत्तममुपास्महे प्रोद्यदादित्यसङ्काशम् भक्तानुग्रहतत्परम् सुविवेकम् सुधासक्तम् रघुत्तममुपास्महे सुजनाभीष्टदातारम् कामधेनुम् सुरद्रुमम् चिन्तामणिम् दयापूर्णम् रघुत्तममुपास्महे एकादशी पुण्यदिने श्रीशपादार्पिताखिलम् रघुवर्यकृपापात्रम् रघुत्तममुपास्महे भक्तवृन्दाघराश्यग्निम् मूलरामार्पिताशयम् वृन्दावने समासीनम् रघुत्तममुपास्महे एकादशानि पद्यानि पठेदेकादशी दिने रघुत्तमगुरोः प्रीतिपात्रम् स तु भवेन्नरः श्रीराघवेन्द्रवरनामकसत्सुतेन श्रीवेङ्कटाभिधयुजा गुरुमानसेन श्रीमद्रघुत्तमसुपूर्णदयाबलेन स्तोत्रम् कृतम् गुरुवरः समतिम् विदद्यात् इति श्रीरघुत्तमतीर्थस्तोत्रम्।